काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन च मूर्खाणां निद्रया कलहेन वा। काव्यशास्त्रानुरसिकाः प्रियाः श्रोतृवर्याः, भवतां स्नेहेन आशिषा च संस्कृत साप्ताहिकी कार्यक्रमः एषः नित्य प्रतिदिनं वृद्धिं प्रसिद्धिं च समवाप्नोति। एतदर्थं सहृदयेन सर्वेभ्यः आभारकुसुमानि। साम्प्रतिके साप्ताहिकी कार्यक्रमे भवतां समेषां हार्दिकम् अभिनन्दनम्। सप्ताहस्य एतस्य नवाङ्कमादाय समुपस्थितोऽस्मि अहं सुरेश चन्द्र शर्मा। प्रियाः विद्याधराः श्रोतारः, यथा भवन्तः जानन्ति यत् कार्यक्रमस्य एतस्य शुभारम्भः भवति सुभाषितेन सह। सम्प्रति सुभाषित प्रभागं प्रस्तौति अस्माकं सहयोगी डॉक्टर रूपलालः शर्मा। नहि कश्चिद् विजानाति किं कस्य श्वः भविष्यति, अतः श्वः करणीयानि कुर्यादद्यैव बुद्धिमान। अर्थात किसी को नहीं पता कि कल क्या होने वाला है, इसलिए जो भी कार्य करना है उसे आज ही कर लें, यही बुद्धिमत्ता है। मान्याः सारस्वत सेविनः, भगवतः मर्यादा पुरुषोत्तमस्य इच्छया एव चलायमानम् एतत् जगत्। भगवत् श्रीराम स्तुति परम प्रसंग प्रभागं प्रस्तौति अस्माकं सहयोगी नरेंद्र दत्त सेमवालः। अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपते रखिलं मधुरं मधुराधिपते रखिलं मधुरं वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं चलितं मधुरं भ्रमितं मधुरं मधुराधिपते रखिलं मधुरं मधुराधिपते रखिलं मधुरम्। अहो कियत् मधुरस्वरेण प्रस्तुता एषा श्रीरामस्तुतिः। धन्यवादाः अस्माकं सहयोगी वर्येभ्यः। संस्कृत सूक्ति सौरभेण सुरभिताः प्रियाः श्रोतारः, चलायमाने जगति नित्यं दरीदृश्यन्ते नैके घटनावृत्तान्ताः। एतेषां संकलनेन सह साप्ताहिकी वार्ता प्रभागे समुपस्थिता अस्माकं सहयोगिनी डॉक्टर सुषमा शर्मा। राष्ट्रपति प्रधानमन्त्री रक्षामन्त्री सेना प्रमुखः च विजय दिवसमालक्ष्य कार्यक्रमे एकस्मिन् समाविष्टाः। प्रधानमन्त्रिणा उदीरितं यत् संयुक्त राष्ट्र मुख्यालये महात्मा गान्धिनः प्रतिमां विलोक्य भारतीयाः गौरवान्विताः। विदेशमन्त्रिणा सुब्रह्मण्यम जयशंकरेणोदीरितं यत् आतंकवादं समूलं नाशार्थं ऐक्यभावं सुनिश्चितीकरणम् आवश्यकं वर्तते। भारतदेशेन अग्निपञ्च प्रक्षेपास्त्रं सुसफलतया रात्रिपरीक्षणं विहितम्। प्रक्षेपास्त्रमिदं 5,000 किलोमीटरमितं लक्ष्यं साधयितुं सक्षमं विद्यते। परीक्षणं च ओडिशायाः एपीजे अब्दुल कलाम द्वीपात् विहितम्। रक्षास्रोतांसि सूचयन्ते यत् एतेन प्रविधि उपकरणेषु समर्थता क्षमता च विवर्धयति। विधिमन्त्रिणा किरेन रिजिजू वर्येणोक्तं यत् नूतन प्रणाली विरचनं यावत् उच्च न्यायपालिकायां रिक्तपदानां प्रकरणं यथावत् स्थास्यति। बिहार राज्ये विषयुक्त मद्यपानात् मृतकानां संख्या विवर्ध्य 53 संजातास्ति। प्रियाः संस्कृतियुताः श्रोतृवर्याः,
सम्प्रति कार्यक्रमस्य एतस्य महत्वपूर्णः प्रभागः साक्षात्कार प्रभागः, यत्र महान्तः ज्ञान विज्ञानधारिणः महानुभावाः स्वीय ज्ञान गंगा प्रवाहेण अस्मान् अनुरञ्जयन्ति। एतस्मिन् क्रमे अद्य अस्माभिः सह आकाशवाण्यां समुपस्थिताः सन्ति बिहारस्थस्य कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य दर्शन धर्मशास्त्र संकायाध्यक्षः प्रोफेसर श्रीपति त्रिपाठी वर्याः। संवादं च समाचरति अस्माकं सहयोगिनी डॉक्टर साधना शर्मा। नमो नमः। अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति विविध शास्त्र निष्णाताः, अनेकैः सम्मानैः समलङ्कृताः, विविध ग्रन्थानां प्रणेतारः, प्राक्तन धर्मशास्त्र विभागाध्यक्षाः, संकायाध्यक्षाश्च प्रोफेसर श्रीपति त्रिपाठी महोदयाः। ते अधुना कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये प्राचार्यपदे कुलानुशासकपदे च नियुक्ताः सन्ति। संस्कृतस्य विशेषतः धर्मशास्त्रस्य प्रचारे प्रसारे च एते संलग्नाः सन्ति। भवताम् आकाशवाण्याः पक्षतः स्वागतम्। आकाशवाणीं प्रति बहवः धन्यवादाः आभाराश्च सर्वेषां श्रोतॄणां कृते मम सादरं नमस्काराः। आचार्याः, सर्वप्रथमं कथयन्तु कथं संस्कृते तत्रापि धर्मशास्त्रे भवतां प्रवृत्तिः जाता। मम जन्म आचार्य शिवपूजन त्रिपाठी, रामाज्ञा त्रिपाठी, यमुना प्रसाद त्रिपाठी, पंडित गंगाधर त्रिपाठी प्रभृतीनां संस्कृतज्ञानां कुले जातम्, यत्र केवलं संस्कृतस्य संस्कारस्य च प्रभुत्वमासीत्। आनुवंशिक रूपेण मत्कुले धर्मस्य धर्मशास्त्रस्य च प्रचलनमस्ति। मम पितामहचरणाः पंडित यमुना प्रसाद त्रिपाठी महोदयाः स्वनामधन्याः धर्मशास्त्रिणः, ये मुजफ्फरपुरस्थ धर्मसमाज संस्कृत महाविद्यालयस्य संस्थापकाः स्मृतिपुराणाध्यापकाः आसन्। आत्मा वै जायते पुत्रः इत्युक्तिम् अनुसृत्य मम पितृचरणाः पंडित गंगाधर शर्म त्रिपाठी महोदयाः तस्मिन्नेव संस्थाने स्वकीय पितृचरणानां सेवानिवृत्त्यनन्तरं तस्मिन्नेव पदे नियुक्ताः जाताः, यस्मिन् पदे तेषां पितृचरणाः कार्यरताः आसन्। ममाग्रजाः राष्ट्रपति सम्मानिताः प्रोफेसर वाचस्पति शर्म त्रिपाठी महोदयाः अपि विविध संस्थानेषु धर्मशास्त्रस्याध्यापनं कुर्वाणाः कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य धर्मशास्त्र विभागाध्यक्ष पदात् सेवानिवृत्ताः। अहमपि तेषाम् आशीर्वादेन धर्मशास्त्र शिक्षणे एव संलग्नोऽस्मि। पूर्णतः संस्कृतनिष्ठ धर्मशास्त्रीय परंपरायां मम पालनं संजातं, तथा चाहं धर्मशास्त्रीय संस्कारैः सुसंस्कृतः। अतः संस्कृते विशेषतः धर्मशास्त्रे स्वाभाविक रूपेण मम प्रवृत्तिर्जाता। भवद्भिः विविधाः ग्रन्थाः रचिताः। ग्रन्थानां किम् अस्ति वैशिष्ट्यम्? अस्माकं श्रोतृजनान् उद्बोधयन्तु। मया 8 ग्रन्थाः प्रणीताः सम्पादिताश्च। तेषु प्रथमः महाकवि कालिदासस्य कृतिषु धर्मशास्त्रस्य प्रभावः। अत्र मया विवेचितं यत् महाकवि कालिदासेन स्वकीय ग्रन्थेषु प्रकटिताः विचाराः पूर्णतः धर्मशास्त्रसम्मताः। मम द्वितीया रचनास्ति स्त्रीधनमीमांसा। अस्मिन् ग्रन्थे प्रायशः सर्वैः धर्मशास्त्रकारैः प्राधान्येन प्रतिपादितस्य स्त्रीधनविषयस्य समीक्षात्मकं विवेचनं विधाय मया तद्विषयकानां धर्मशास्त्रीयविचाराणाम् आधुनिकहिन्दुविधौ कथं समावेशः, का च उपयोगिता इत्यादयः विषयाः प्रकटिताः। मम तृतीयो ग्रन्थः वर्तते स्मृतिनिबन्धावली प्रथमो भागः। अस्मिन् ग्रन्थे धर्मशास्त्रस्य प्रमुखविषयान् अधिकृत्य 38 संख्यकाः शोधनिबन्धाः मया प्रणीताः। चतुर्थः ग्रन्थः भारतीय सभ्यतायां संस्कृतौ च स्त्री इति, यत्र स्त्रीधर्मस्य वर्णनं विधाय स्त्रीणां समाजे महत्त्वम् उपयोगितादयः विषयाः प्रतिपादिताः। पंचमे ग्रन्थे याज्ञवल्क्यसारे मया याज्ञवल्क्यस्य धर्मशास्त्रीय विचाराणां संक्षिप्तं परञ्च सारगर्भितं वर्णनं कृतम्। षष्ठः ग्रन्थः कर्मकाण्डस्य, यत्र श्यामापूजनविधिः, पूजने विशेषतः ध्यातव्याः विषयाश्च संकलिताः। सप्तमाष्टम ग्रन्थौ सम्पादनभूतौ, तौ मिथिलामाहात्म्यं श्रुतबोधौ।
मिथिला माहात्म्यस्य हिन्द्यामनुवादः मैथिली भाषायामनुवादश्च मया कृतः। श्रुतबोधः पितामहचरणैः विरचितः छन्दग्रन्थः। तस्य वैशिष्ट्यं यत् छन्दसाम् उदाहरणानि कालिदासैव न शृङ्गारिकानि अपि च बालकानां कृते शिक्षाप्रदाने। आचार्याः धर्मशास्त्रस्य प्रचारे संलग्नाः सन्ति। आचार्याः वयं ज्ञातुम् इच्छामः यत् एतत् शास्त्रं किं शिक्षयति। यदि भिन्नाः धर्मावलम्बिनः सन्ति तर्हि वयम् एकीभूय किं स्थातुं शक्नुमः। धर्मः भारतीयसंस्कृतेर्मूलाधार इत्यत्र नास्ति कोऽपि सन्देहः। प्राचीनकालादारभ्याद्यावधिं यावत् समस्तसृष्टेः मूलाधारोऽपि धर्म एव। धर्मः भवति समाजस्य सृष्टेश्च सञ्चालनाय निर्मिताः नियमाः। यैः नियमैः आबद्धाः सर्वे जनाः परस्परं भावयन्तः इति कथनस्य सार्थक्यं प्रतिपादयन्ति। कोऽपि धर्मः कस्याप्यन्यस्य धर्मस्य विरोधे नास्ति। यदि कोऽपि धर्मः कस्याप्यन्ये धर्मे बाधां करोति तर्हि स कुधर्मः। यथाह महाभारते धर्मयो बाधते धर्मो न स धर्मः कुधर्मतत् अविरोधात् यो धर्मः स धर्मः सत्यविक्रमः। भारतीय जैन बौद्ध सिख धर्मादयः वैदिक धर्मस्य परिपूरकाः न तु भेदकाः। एवमेव ईसाई इस्लाम यहूदी इत्यादयः वैदेशिकाः धर्माः ईश्वरीय शक्तेः संस्थापकाः। मार्गस्य भिन्नतया तेषु मतभेदाः अवलोक्यन्ते, परञ्च मूलरूपेण कुत्रापि मतभेदः नास्ति। आचार्याः यदि धर्मशास्त्रस्य भारतस्य संविधानेन तुलनां कुर्मः तर्हि भवताम् अस्ति किं मतम्? भारतीय धर्मे संविधाने च नास्ति मतभेदः। यतो हि भारतीय धर्मस्य संस्थापकानां मौलिक ग्रन्थानां रचना अतिप्राचीन काले जाता, येषु तात्कालिक संस्कृतेः व्यवस्थायाश्च प्रभावः दृश्यते। तेष्वपि प्राचीन ग्रन्थेषु धर्मज्ञैः स्वीकृतं यत् देशकाल परिस्थितिं चावलोक्य आचरणे परिवर्तनं भवति। तमवलोक्यैव भारतीय संविधान निर्माणकर्तृभिः भारतीय संविधाने आवश्यकं परिवर्तनं कृतं। भविष्येपि परिवर्तनं करणीयम्। भवतां वचनैः वयम् अनुगृहीताः। आचार्याः मम पक्षतः आकाशवाण्याः पक्षतश्च धन्यवादाः। आकाशवाणीं प्रति बहवः धन्यवादाः आभाराश्च। सर्वेषां श्रोतॄणां कृते मम सादरं नमस्काराः। त्रिपाठी महोदयानां प्रेरकाशीर्वचांसि वयं धन्याः। तेभ्यः सादरं प्रणामः। ज्ञान रसिकाः मित्राणि, सम्प्रति समयः कार्यक्रमे संस्कृत दिग्दर्शन प्रभागश्च एषः प्रस्तूयते अस्माकं सहयोगिन्या डॉक्टर सुषमा शर्मणा। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये स्नातकोत्तर व्याकरण विभागद्वारा 3 दिवसीय कार्यशालायाः आयोजनं सञ्जातम्। वाराणस्यां डीएवी महाविद्यालये संस्कृत वैदिक गणितीय मूल्यात्मक पाठ्यक्रमः प्रारब्धः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये दरभंगा बिहार राज्ये बिहार झारखंड राज्यस्तरीय शास्त्रीय स्पर्धाः सुसफलतया सम्पन्ना जातास्ति। लगमा स्थिते जगदीश नारायण ब्रह्मचर्याश्रम संस्थापकस्य ब्रह्मचारिणः 12तमः पुण्यतिथिः समारोहपूर्वकः आयोजितः। अवसरेऽस्मिन् तस्य समाधौ अरुणचारिणैः शिष्यैः च पूजार्चनां विधाय पुष्पाञ्जल्यः समर्पिताः। तत्रान्तरे च भोजम् अपि आयोजितम्। प्रियाः संस्कृत सम्पोषकाः श्रोतारः, अग्रे चलामः कार्यक्रमस्य बालवल्लरी इत्येतत् प्रभागं प्रति। बालेभ्यः अनुरञ्जकं शिक्षा संस्कृतियुतं प्रभागं प्रस्तौति अस्माकं सहयोगिनी डॉक्टर साधना शर्मा। बालाः कथं सन्ति? अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति काकस्य उपायः। कश्चन महावृक्षः आसीत्।
तत्र कश्चन काकः पत्न्या सह वसति स्म। तस्मिन् एव वृक्षस्य कोटरे कश्चन कृष्णः सर्पः अपि वसति स्म। यदा काकी प्रसूता भवति तदा कृष्णः सर्पः तस्याः शावकान् खादति स्म। एतेन काकः काकी च महत् दुःखम् अनुभवतः स्म। तदानीं काकः एकम् उपायम् अचिन्तयत्। काकः उड्डयनं कुर्वन् नगरम् आगतवान्। तत्र महाराजस्य प्रासादस्य सरोवरे अन्तःपुरस्त्रियः जलक्रीडायां मग्नाः आसन्। तासां वस्त्राणि आभरणानि च सरोवरस्य सोपानेषु स्थापितानि आसन्। काकः तत्र गतवान्। एकं स्वर्णहारं स्वीकृत्य अरण्याभिमुखं प्रस्थितवान्। तद्दृष्ट्वा राजभटाः काकम् अनुसृतवन्तः। काकः अरण्यम् आगत्य महावृक्षस्य कोटरे तं हारं पातितवान्। स्वयं दूरं गतवान् च। राजभटाः तत्र आगतवन्तः। कोटरे ते हारं दृष्टवन्तः। तदा तत्र स्थितः कृष्णसर्पः कोपेन बहिः आगतवान्। राजभटाः दण्डप्रहारेण तं मारितवन्तः, हारं च नीतवन्तः। तदनन्तरं काकः पत्न्या सह सुखेन अजीवत्। अतएव बालाः उपायेन हि यत् कुर्यात् तन्न शक्यं पराक्रमैः। ज्ञानवल्लरी वृताः प्रियाः श्रोतारः कार्यक्रमे सम्प्रति चलामः एकं भारतं श्रेष्ठं भारतम् इत्येतत् प्रभागं प्रति बंगला भाषायां राष्ट्रियध्वज विषयपरकं प्रभागं प्रस्तौति अस्माकं सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति त्रिवर्णध्वजः भारतस्य राष्ट्रीय ध्वजः अस्ति। पहला वाक्य है भारत का राष्ट्रीय ध्वज तिरंगा झंडा है। बंगाली में भारतेर जातीय पताका तिरंगा पताका। द्वितीयं वाक्यमस्ति राष्ट्रीय ध्वजस्य मध्ये नीलवर्णस्य चक्रः अस्ति। दूसरा वाक्य है राष्ट्रीय ध्वज के बीच में नीले रंग का चक्र है। बंगाली में जातीय पताकार माझखाने एकटी नील वृत्त रयेछे। तृतीयं वाक्यमस्ति ध्वज मध्ये चक्रे 24 अराः सन्ति। तीसरा वाक्य है ध्वज के मध्य में स्थित चक्र में 24 तीलियां हैं। बंगाली में जातीय पताकार माझखाने अवस्थित चक्रे 24 मुखपात्र रयेछे। चतुर्थं वाक्यमस्ति एते अराः अहोरात्रं परिश्रमस्य परिचायकाः सन्ति। चौथा वाक्य है यह तीलियां अहर्निश परिश्रम करने का परिचायक हैं। बंगाली में एई मुखपात्र किंबा अहर्निश दिन रात्र परिश्रमेर लक्षण। पंचमं वाक्यमस्ति देशे राष्ट्रीय उत्सवेषु त्रिवर्ण ध्वजस्य ससम्मानम उत्तोलनम भवति। पांचवा वाक्य है पूरे देश में राष्ट्रीय उत्सवों पर तिरंगा झंडा फहराया जाता है। बंगाली में सारा देशे जातीय उत्सवे तिरंगा पोताका उत्तोलन करा होय। धन्यवादाः। अहो कियत् सारल्येन अस्माकं सहयोगिन्या प्रस्तुतानि बंगला भाषायां राष्ट्रियध्वजपरक वाक्यानि। धन्यवादाः। प्रियाणि मित्राणि कार्यक्रमे सम्प्रति समयः आन्वीक्षिकी इति प्रभागस्य। प्रभागेऽस्मिन् ऐतिहासिकानि तथ्यानि सम्प्रति प्रस्तूयन्ते शृण्वन्तु। दिसम्बर मासस्य 3 दिनाङ्के देशस्य प्रथमः राष्ट्रपतिः डॉक्टर राजेन्द्र प्रसादः जन्म लब्धवान्। दिसम्बर मासस्य 3 दिनाङ्के विश्वस्य भीषणतमा औद्योगिक त्रासदी भोपाले घटिता आसीत्। दिसम्बर मासस्य 4 दिनाङ्के भारतीय नौसैन्य दिवसः समाचर्यते। अहो प्रियाणि मित्राणि सम्प्रति समागता अस्माकं प्रस्थानवेला। कार्यक्रमविषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। तदर्थम् अस्माकं ईमेल सङ्केतः अस्ति संस्कृतसाप्ताहिकी SANSKRITSAPTAAHIKEE@gmail.com। अग्रिमे सप्ताहे नवाङ्केन सह पुनः
उपस्थास्यामः, मिलिष्यामः। भूयात् तावत् शुभं मङ्गलम्। आज्ञापयन्तु। जयतु भारतं, जयतु संस्कृतं। नमो नमः।